श्री गणेश शारदा गुरुभ्यो नमः। अस्मद्गुरुचरणारविन्दाभ्यां नमो नमः। आदित्यादि नवग्रह देवताभ्यो नमः। Here the Brihajataka Hora Shastra 20th chapter Mishra Prakaranam or Pragirnaka Prakaranam. स्वर्क्षतुङ्गमूलत्रिकोणगाकण्डकेषु यावन्त आस्थिताः सर्व एव ते न्यून्यकारकाः कर्मगस्तु तेषां विशेषतः। स्वर्क्षतुङ्गमूलत्रिकोणगाकण्डकेषु यावन्त आस्थिताः सर्व एव ते न्यून्यकारकाः कर्मगस्तु तेषां विशेषतः। कर्कडोदयगते यथोडुबे स्वच्छगाकुदयमार्कसूरयः कारगा निगदिता परस्परं लग्नगस्य सकलोऽम्बरम्बुगा। कर्कडोदयगते यथोडुबे स्वच्छगाकुदयमार्कसूरयः कारगा निगदिता परस्परं लग्नगस्य सकलोऽम्बरम्बुगा। स्वत्रिकोणोच्चगो हेतुरन्यस्य यदि कर्मग सुहृत्तद्गुणसम्पन्न कारकश्चापि सस्मृता। स्वत्रिकोणोच्चगो हेतुरन्यस्य यदि कर्मग सुहृत्तद्गुणसम्पन्न कारकश्चापि सस्मृता। शुभं वर्गोत्तमे जन्म वेसिस्थाने च सद्ग्रहे अशून्येषु च केन्द्रेषु कारकाख्यग्रहेषु च। शुभं वर्गोत्तमे जन्म वेसिस्थाने च सद्ग्रहे अशून्येषु च केन्द्रेषु कारकाख्यग्रहेषु च। मध्ये वयस सुखप्रदा केन्द्रस्था गुरुजन्मलग्नपाः पृष्ठो भयगोदयर्क्षगा स्वान्द्यन्दः प्रथमेषु पागदाः। मध्ये वयस सुखप्रदा केन्द्रस्था गुरुजन्मलग्नपाः पृष्ठो भयगोदयर्क्षगा स्वान्द्यन्दः प्रथमेषु पागदाः। दिनकररुधिरौ प्रवेशकाले गुरुभृगुजौ भवनस्य मध्ययातौ रविसुतशशिनौ विनिर्गमस्थौ शशितनय फलदस्तु सर्वकालम्। दिनकररुधिरौ प्रवेशकाले गुरुभृगुजौ भवनस्य मध्ययातौ रविसुतशशिनौ विनिर्गमस्थौ शशितनय फलदस्तु सर्वकालम्। Thus ends the 20th chapter of Brihajataka Hora Shastra Pragirnaka Adhyaya or Mishra Prakaranam. The mixed result. This chapter detailed typical situations and the extraordinary combinations of planets, role of planets in the different part of the sign, etc. Please see, study and subscribe S4 Shastra. Thank you.